कर्तुराज्ञया प्राप्यते फलम् कर्म किं परम् कर्म तज्जगम् कृतिमहोदधौ पतनकारणम् फलमशाश्वतम् गतिनिरोधकम् ईश्वरार्पितम् नेच्छयाकृतम् चित्तशोधकम् मुक्तिसाधकम् कायवाङ्मनकार्यमुत्तमम् पूजनम् जपश्चिन्तनम् क्रमात् जगदीशधीयुक्तसेवनम् अष्टमूर्तिभृदेवपूजनम् उत्तमस्तव दुष्टमङ्गलः चित्तजम् जप ध्यानमुत्तमम् आद्यधारया श्लोकसारमम् सरलचिन्तनम् विरलतत्परम् भेदभावनात् सोऽहमित्यसौ भावनाभिदा भावनीमता भावशून्यभावसुस्थितिः भावनाबलात् भक्तिरुत्तमा हृत्स्थले मनः स्वस्थता क्रिया भक्तियोगबोधाश्च निश्चितम् वायुरोधनाल्लीयते मनः जालपक्षिक्रोधसाधनम् चित्तवायवश्चित्क्रियायुक्ताः साधयोद्वयी शक्तिमूलका भयविनाशने उभयरोधने लयगतम् पुनर्भवति नो मृतम् प्राणबन्धनाल्हीनमानसम् एकचिन्तनाशमेत्रिणः नष्टमानसोत्कृष्टयोगिनः कृत्यमन्त्रियम् स्वस्थितिम् यः दृश्यवानितम् चित्तमात्मनः चित्वदर्शनम् तत्त्वदर्शनम् मानसम् त्रिकिम् मार्गणे कृते नैव मानसम् मार्गार्जवान् वृत्तयस्त्वहम् वृत्तिमाश्रिताः वृत्तयो मनो विद्यहम् मनः अहमयम् कुतो भवति चिन्वतः ऐपतत्यहम् निजविचारणम् अहमिनाशभाग्यहमहम् तज स्फुरति स्वयम् परमपूर्णसत् इदमहम् पदाभिक्षमन्वहम् अहमिलीनकेऽप्यलयसत्तज विग्रहेन्द्रिय प्राणधीतमः साहमेकसज्जडम् ह्यसत् सत्त्वभासिका चित्त्ववेतरा सत्तयायिके चित्तयायकम् ईशजीवयोर्वेषधीभिदा सत्स्वभावतो वस्तु जीवनम् वेदहानः स्वात्मदर्शनम् ईशदर्शनम् स्वात्मरूपणः आत्मसंस्थितिः स्वात्मदर्शनम् आत्मनिर्द्वयादात्मनिष्ठता ज्ञानवर्जिता ज्ञानहीनचेत् ज्ञानमस्ति किम् ज्ञातुमन्तरम् किं स्वरूपमेत्यात्मदर्शने अव्यया भव पूर्णचित्सुखम् बन्धमुद्यतीतं परम् सुखम् विन्दति गती वस्तु दैविकः अहमपेतकम् निजविभानकम् महदिदम् तपो रमणवागियम्